श्रीयकान्ताय कल्याणनिधये निधयेतिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मीसर्वलोकसुखोऽभिरमचक्षुषे चक्षुर्मल्लोकानां वेङ्कटेशाय मङ्गलम् श्रीवेङ्कटाद्रिशृङ्गाग्रमङ्गलाभरणालये मङ्गलानानिवासाय श्रीनिवासाय मङ्गलम् सर्वावयवसौन्दर्यसम्पदां सर्वचेतसां सदा सम्मोहनायास्तु वेङ्कटेशाय मङ्गलम् नित्याय निरवध्याय सत्यानन्दचिदात्मने सर्वान्तरात्मने श्रीमद्वेङ्कटेशाय मङ्गलम् स्वतः सर्वविदे सर्वशक्तये सर्वशेषिणे सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलम् भय नास्ति कदाचन अपुत्र लभते पुत्राणा निर्धन धनवाप्नित रोगार्थमुच्यते रोगात् बद्धमुच्यते बन्धनात् यद्यदिष्टतं लोके तत्प्राप्त्युन्य संशया ऐश्वर्यराजसन्मान भुक्ति मुक्ति फलप्रदं सर्वेश्वर्यप्रदानुना सर्वमङ्गलकारकं मायावी परमनन्दात् व्यक्ता वैकुण्ठतं स्वामी पुष्करणी तीरे रमया सह मोदते कल्याणादूतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। श्रीकृष्णार्पणमस्तु। श्रीकृष्णार्पणमस्तु। शुभं भवतु। श्रीगोविन्दाय अर्पणमस्तु। चरणार्पणमस्तु। श्रीबालाजी चरणार्पणमस्तु।